श्रीगुरुभ्यो नमः दशकम् नार्पति इरण्ड् शकटासुरवदम् कदा बिजम्मर्क्षदिने तव प्रभो निमन्त्रितज्ञादिवदो महीसुरा महानसस्त्वां सविदे निधायस महानसादौ ववृते व्रजेश्वरी ततो भवत्रा न नियुक्तबालकप्रभीतिसङ्क्रन्दनसङ्कुलारवैः विमिश्रमश्रावि भवत्समीपतः परिस्फुटद्दारुचटारवः ततस्तदा कर्णनसम्भ्रमश्रमप्रकम्भिवक्षो जराव्रजाङ्गनाः भवन्तमन्तर्ददृशुः समन्ततः विनिष्पदद्दारुणदारुमद्यगं शिशोरहो किं किमभूदिति धृतम् प्रधाव्यनन्दः पशुपाश्च भूसुराः भवन्तमालोक्य यशोदयादृतं समाश्वसन् अश्रुजलार्द्रलोचनाः कस्को नु कौतस्कुतयेष विस्मय विशङ्कटं यच्छकटं विपाटितं न कारणं किञ्चिदिहेति ते स्थिताः स्वनासिका दत्तकरास्त्वदीक्षकाः कुमारकस्यास्य पयोदरार्तिनः प्ररोदने लोलपदाम्बुजाहतं मया मया दृष्टमनो विपर्यगात् इतीशते पालकबालका जहुः बिया तदा किञ्चित् जानतामिदम् कुमारकाणाम् अतिदुर्घटं वचः भवत्प्रभावा विदुरैरितीरितं मनागिवा शङ्क्यतदृष्टपूतनैः प्रवाह्लताम्रं किमिदं पदं क्षतं सरोजरं यौ नु करौ विरोजितौ इति त्वदङ्गमापस्पृशुरङ्गणा जनाः अये सुतं देहि जगत्पते कृपा तरङ्गपातात् परिपातमद्य मे इति स्म सङ्गृह्य पिता त्वदङ्गकं जातकण्टकः अनो निलीनः किल हन्तुम् आगतः सुरारिरेवं भवता विहिंसितः रजो बिनो दृष्टम् अमुष्य तत्कथं सशुद्धसत्त्वे त्वयिलीनवान्द्रुवम् प्रपूजितैस्तत्र ततो द्विजातिभिः विशेषतो लम्भितमङ्गलाशिषा व्रजं निजैर्बाल्यरसैर्विमोहयन् मरुत्पुरादीशरुजां जहीहि मे श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः